कवियः पतयन्ति जवाहरसितस्य धारा अर्घोपादीकाशाभिन्दोजीमानः सुगन्धिं कुशिवर्धनं मारुवारुगमिव बन्धनादितो क्षीयमामिताता। द्रव्यं लेपयामि, नैवेद्यं पुरतो संस्थाप्य धूपमाघ्रापयामि, दीपं दर्शयामि, धूम्रसि। देवानामसि हरिनवदोषसमिदं प्रविदं द्विशतमं ते बहोदमं वनस्पतिरसोभूरन्धादिवं आवेशं देवानां धूपोऽयं प्रतिष्ठिता प्रच्छदीपमं चन्द्रमासौ सूर्यो वाजायत शोकादायुष्य प्राणशोभ जगजायत प्रच्छदीपं दर्शयामि सूर्यादिमग्नेभ्यो। महारुद्र यज्ञ भऽ रहल है, तऽ सोचलहुँ जे अहूँ सबके किछु छवि देखा दी। रुद्रेभ्यो नमः। दक्षिणाद्रव्यम् ॐ हिरण्यगर्भः शमवर्तताग्ने भूतस्य जातः पतिरेक आसीदासदत्तारपृथिवीं द्यामुदैवां तस्मै देवाय हविषा विधेम। ॐ कृपायाः पूजायाः सुब्रह्मण्यार्थे दक्षिणां समर्पयामि। श्री सुजातिमग्रहेभ्यो नमः। इन्द्रादिदशपालदेवताभ्यो नमः। जहाधिदेवताभ्यो नमः। प्रत्याधिदेवताभ्यो नमः। असङ्ख्या रुद्रेभ्यो नमः। प्रार्थये ब्रह्मा मुरारी त्रिपुरा तारे भानो शशि पुरश्च गुरोस्य शुक्रः सर्वे ग्रहाः शान्तिकरा भवन्तु। सूर्यमथेन्दुरो च पदवी सर्वमङ्गलं मङ्गलम्। सदमोदे च गुरु च गुरुता शुक्रं सुखं संसने राहु बाहुबलं करोतु सततं यशो गुणस्योनिधि नित्यां प्रीत्या भवन्तु मम ते सर्वे अनुकूलाग्रहाः। त्वं न जानामि कीदृशोऽसि महेश्वर, यादृशोऽसि महादेव तादृशाय नमो नमः। प्रार्थना पूर्व नमस्कारान् समर्पयामि। सूर्याद्यन्तानन्त देवता सहित भगवान संख्यात देवताः प्रियंता नमो। जल गिरा के आ जाइए आप कुंड की। नवग्रह देवता का पूजन संपन्न हुआ और भगवान अग्निदेव का प्राकट्य होने के उपरांत हम लोग यहाँ पे जितने भी देवताओं का आवाहन किए हैं, उनके निमित्त केसु नहीं है। हवन करेंगे। अपने अपने स्थान पर बैठ जाएंगे सभी यजमान जी और अभी हवन, हवन के बाद आरती होगी और।